ब्राह्मणों समगमासीत् बाहो राजन्यः चंद्रमा मनसो जाता चक्षुः सूर्यो जायता सोत्रान्वय चप्राण चमुखादन जायता नाभ्या आसीनन्द्रं शेषोदयः सोत्रधा पुष्टाः वसन्तोषासीदाजं ग्रेस्वेद्वासनदवि सप्तास्यासन् परिदश्रे सप्तसविताः कृताः देवालिकिगन्धन्वाना वदनपुरकं पशुमानिग्नेन देवास्तानि धर्माणि विदमान्यासन्नः देहनाकं महिर्वाणः सुत्रपूर्वे शान्त्याः सन्ति देवाः इदं कृष्णविक्रमे त्रेदानि तदे पदं समूढस्माकं सुरीश्वाः लक्ष्मी नारायणाभ्यां नमः महाभिषेकं समर्पयामि महाभिषेकान्ति आचमनजलं समर्पयामि शुद्धबालः समशुद्धबालो मणिवालसाशिनः श्वेतः श्वेताक्षो ऋणस्ते रुद्राय वसुदे करुणाजामा उल्तानवरूपः पारजन्यः ब्रह्मञ्चदान्वनस्तुमयो रात्रोर्जामा यास्यते हस्तकवः भराता भगवौ भवः वचनं समर्पयामि वस्त्रम् ओम सुजातो ज्योतिका सदिनमे प्रभो मे अर्धानि पुष्पाणि पूजा कृतावा पुष्पसमालिकां समर्पयामि काण्डात् वरोर्हन्ते वर्गः वर्गस्वरे एवानो धूमेन सहस्रेण शरीरचो तुलसी पत्राणि तुलसी मेह रोमांचर रोमांच मंजरी ओमोक्षपदं अर्पयामि हरिप्रियो तुलसी पत्रं समर्पयामि अहिर्वा भोगे हे प्रजे दिवा होञ्जाया हे तिम्बरवाधवान अस्माकं स्वावयुनान विद्वान् कुमारवान् संपरिपा सुविसदः त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिन्द्रा प्रचोक्षमा प्रदातः नाम पूजनं वामसीलक्षं गृहीत्वा मैं हाथ लेंगे। ओम विष्णवे नमः ओम जनार्दनाय नमः ओम पद्मनाभाय नमः ओम प्रजापतये नमः ओम चक्रधराय नमः ओम त्रिविक्रमाय नमः।